ऋग्वेदपरिचयः वेदपादस्तवश्च प्रस्तोता श्री SV श्यामभट्टः बेङ्गलूरु। अत्र प्रतिपाद्यविषयाः उपोद्घातः, ऋग्वेदस्य होतृवेदत्वं, ऋग्वेदे देवताः, यज्ञे ऋत्विजः, ग्रन्थस्य इयत्तापरिचयः इत्यादि भवति। तदनन्तरम् अध्ययननियमाः होमः, देवतापरिग्रहः, प्रत्यर्चं ऋष्यादिव्यवस्था च प्रतिपाद्यते। अनन्तरं तर्पणं, पुरश्चरणं, ऋग्वेदीयमण्डलानि, तत्र पदपाठः, विकृतयः इत्यादि अंशाः प्रतिपाद्यन्ते। अनन्तरं केषाञ्चन ऋङ्मन्त्राणाम् अर्थविवरणं भवति। अनन्तरं देम्बे महाराजानां दत्तपुराणविषये, तेषां ऋग्वेदपादस्तुतिविषये च प्रस्तावः भवति।